आम्। अस्तु, अधुना आरम्भं कुर्मः। सर्वेभ्यः नमस्कारः। सम्यक् खलोः 36 सर्गे सुस्वागतम्। अद्य शनिवासरः 8 अस्ति, ज्येष्ठमास शुक्लपक्षपञ्चमी, विश्वावसु शालिवाहनसंवत्सर अनुसारे 1947 अथवा विक्रम संवत्सरस्य अनुसारे 2082। अद्य श्रीनिधि महोदय अपि उक्तवती सा तस्याः स्वास्थ्यं सम्यक् नास्ति इति, अतः सा केवलं पीपीटी पुटं मात्रं दत्वा गच्छति। अतः अहमेव वीरकम्पराय चरितम् अतः मधुरविजयम् उपरि अहमेव प्रस्तावना ददामि। तथैव वनजा महोदय अपि अद्य स्वास्थ्यं नास्ति, सम्यक् नास्ति कारणेन अद्य न्यायशास्त्रस्य उपरि वक्तुं न शक्नोति। सा उक्तवती अग्रिमशनिवासरे सा वदति इति। अतः अद्य कार्यसूची अस्ति। चित्रस्य वर्णनं कुरु। एषः वयं सर्वे कुर्मः। तदनन्तरम् अग्रे किं भविष्यति, अत्र अहं किञ्चित् नियमः वदामि। सर्वे पात्रं स्वीकृत्य किं वदति अथवा त्वं किं वदसि इति चिन्तित्वा वक्तव्यम्। तदनन्तरं श्रवणसंस्कारः। अत्र मात्रं श्रवणः एव करणीयं। सीमा महोदय केचन अद्य टॉपिक विषयः किम् अस्ति सीमा महोदय? अग्रे वदामि। अस्तु। तदनन्तरं साहित्यं मधुरविजयं। तदनन्तरं स्वपरिचय यदि आयुष जैन महोदय प्रयत्नं करोतु कृपया। अन्तिमे यदि अन्य कोऽपि प्रस्तुतिं कर्तुम् इच्छति या वक्तुम् इच्छति चेत् तदपि कर्तुं शक्यते। अस्तु, अग्रे गच्छामः। चित्रस्य वर्णनं कुरु। एकं चित्रं चिनोतु। तस्मिन् विषये 3 वाक्यानि रचयित्वा अन्यजनान् अवसरं परिणामयतु अथवा समर्पयतु। आयुष महोदय अवगतं वा? यू आर एबल टू फॉलो? Yes, I am able to follow. अस्तु। प्रथमं कः गन्तुम् इच्छति? राहुल महोदय? आम्, वदतु। अहं चित्रं चिनोमि। अस्तु। अहम् अस्मिन् चित्रे चामुण्डी देवी महिषासुरस्य मर्दनं करोति। अस्तु। महिषः भयभीतः अस्ति। चामुण्डी देवी सिंहस्य उपरि आरोहणं करोति। I think you wanted to say sit, is it? Yeah. Or ride? Oh, ride is better, I guess. Arohanam is climbing, no? Yeah, Arohanam is climbing. Yes.
उपविष्टवती उपविष्टति, okay, sits. Upari, Hmm. Upavishti. Driving is what? Chalayati. No. वहति वाहनरूपेण Vasanam karoti. Asanam. वाहनरूपेण उपविशति वा? वाहनरूपेण उपविशति Simhavanam. Sitting on the, you can say Simhavanam, no? उपविष्टः वा? अस्तु, सम्यक् राहुल महोदय। द्वितीयचित्रं मालती महोदय, अस्तु। कृष्ण नवनीतं चोरयति नवनीत पृष्ठे is that flute? न flute नास्ति। Oh, that is for churning. Okay, mantana अस्ति। कृष्ण पश्यति यशोदा मैया यशोदा अम्ब अस्ति वा नास्ति वा? अस्ति वा? अस्ति वा? That's it, no? तृतीयमपि अवशिष्ट। Yeah, first is he's robbing the thing. नवनीतचोरः। Next is there is two manthanas behind. Two manthanas इत्युक्ते I think you should say manthane asti asit. I will check later if it's napumsakling or not. I'll note for myself. Okay. I think it's manthanam, no, or manthana. Okay. Check कृत्वा वदामि। अस्तु। He's looking for his mother, whether his mother is coming. अस्तु, धन्योस्मि मालती महोदय। Third sentence, how to frame it? Whether mother is coming or not. Yashoda Amba. Not Amba. Amba means becomes cow also. Cow also. Amba. Amba's mother, no? Amba. Amba asitva iti. I think the word you're looking for is mischievous, is it? He's looking out for his mother because or if he's looking out if someone is coming also, it's fine. Kopi. सः पश्यति यत् तस्य माता आगता अस्ति वा? आगता अस्ति। Oh, very good. सः पश्यति whether यत् तस्य माता आगता अस्ति वा? आगता अस्ति वा? Okay. Thank you. धन्यवादः। धन्योस्मि सीमा महोदय। अग्रे कः? नमीश महोदय? ओ न वा? नमीश आगत्य पुनः गतवान्। अस्तु, वरुण महोदय, चूस् चतुर्थी चतुर्थ चित्रम्। अस्तु, चित्रं चिनोतु। चिनोतु। पूर्वकाले देवा असुराः भीकरः युद्धमस्ति। युद्धं देवं बहु भीकरः अविजयं प्राप्नोति। they lost it in a very bad way. बहु भीकरः अविजयं प्राप्नोति देवगणः। तस्य विष्णु भगवान he came agatavan. I don't know if I had agatya. So when there is a so you can say agatya if you want to continue the word with something else. Okay. Mohini rupam dharayitva. तस्य विष्णु भगवान मोहिनी रूप आगत्यं समुद्रमंथनम एक समुद्रमंथनम एक idea, sorry, not an idea. विष्णु भगवान समुद्रमंथनम देवः असुरः गणः
uh, you get together and do this task. मेल So Devaha मिलित्वा Asura, मिलित्वा गणाः Devaha मिलित्वा हम्म, गणाः मिलित्वा हाँ okay. So देवः असुरः गणः मिलित्वा समुद्रमन्थनं करोतु अस्य कर्तुम् उपायं ददाति उपायं हम्म, ददातु विष्णु. हम्म, After the Samudra Manthanam Samapti, after Samudra Manthanam, after it ended, नन्तरं समुद्रमन्थनं नन्तरं एकैक समुद्र एकैक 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 हलाहला धन्वन्तरी लक्ष्मी चंद्र उदाहरणम् एकैक थिंग्स क्रमेण sorry क्रमेण what is it? क्रमेण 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 उपविशतु उपविशतु अंकेन Karthik Mohoday, you're doing very good. Upavishatu is instruction. So if you're saying what is happening, say end they with came ti. out of the ocean, I want to say. Upavishati. So you can say, you can use the ti. The Upavishatu would be you're giving instruction. So just change that. I want to say Okay, they wait. Upavishatu. Upavishatu over here means to sit. Hmm. How can something sit? No, I let want him to finish. say they Let came him out of finish the the ocean. sentence. Let him finish the sentence. समुद्रे आगतः आगताः simple. समुद्रे आगतः अन्त्यं अन्ते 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 अमृतमपि आगतः Hmm. ते अमृतमपि असुरगणः भक्षं they should not have it. असुरगणः भक्षं नास्ति इदा thinking this thought विष्णु मोहिनी रूपं धारणं आगतवान्. Dharanam karoti. चिन्तयित्वा चिन्तित्वा चिन्तयित्वा चिन्तित्वा विष्णु मोहिनी रूपं धारणं Kritavan. कृतवान्. You very good attempt, Mahoday. Very You good, yeah. created a very complex sentence. Many mistakes, but very good attempt. Thank you. Thank you. Mantana is pulling. Oh, it's pulling. So then it will not be dve. It will be. Mantana. Mantana, okay. To say they should not consume, we can say te na upabhoktavyaha. ते न उपभोक्तव्याः. Okay. Do not consume. Okay. Okay. Or to simplify te न प्राप्तवन्तः. Okay. Okay. Understood. अस्तु. अग्रे आयुष महोदय वक्तुमिच्छति? Actually, I am about to travel Oh. to my place, so I can try. I am Astu. referring some internet also Please, just to get try. used to it. Okay. The idea is to challenge ourselves. That's it. That's fine. Oh, okay. So it's not at the level of challenge also No that much, worries. but No I will worries. refer. Chinta mast. Okay. So I will describe about this Samudra Manthan, Mhm. this fourth one. Okay. So Kadachit Surasuraha Amritam Praptum Kshirsagaram Mantitum Sankalpitvantah Manthanat Anekani Ratnani Abhavan Airavataha Hasti Uchaishrava Ashvah Kamdhenu Hmm. etc. Lakshmi Devi cha इत्यादि. Ante sorry Ante Dhanvantirah Amrit Kumbham Grahitva Samutthitah Amritam Drishtva Asuraha Tasya Aparan Kartum Adyata Vivadha Jatah Tada Bhagwan Vishnu Mohini Swarupam Sukritva Sundari Rupen स्वीकृत्य. Swikritya Hmm. Okay, Mohini Swarupam Swikritya Sundari Rupen Agatah Mohinyah Rupen Surasuran Mohayan they all get मोहितम् अभवन्. Okay. Tan sadhu upaveshyamas. Mohini surebhya amritam datva Hmm. asuran vanchitva.
denied Asur. He denied Asur. Vanchanam karanam ityukte like cheating, right? Tricking. Yeah, Vanchit Hmm. means No, Vanchit is to to deny, you can say. not to deny. It's like telling they didn't get it. Yeah, Okay. Asuran Vanchitva means they were Vanchit from that. So Amritam Devtanam Datvati. Dattavati. Astu. एवं सुराः अमृतं पीत्वा अमृत्व अमृत्व अमृत्वं प्राप्तवन्तः Astu. असुराः तु वञ्चिताः निराशाः अभवन्. That's it. सम्यक् महोदय, धन्योऽस्मि. नमीश् महोदय, भवान् अपि Yes. एकं चित्रं स्वीकृत्य. पञ्चमचित्रम् अभवत् वा? न अभवत्, परन्तु किञ्चित् आयुष् महोदय दत्तात्रेय उपरि अपि उक्तवान्, परन्तु कृपया वदतु, भवान् अधिकज्ञानी अस्ति. अहं किमपि न जानामि भो, किं वदति. That is the right attitude, but of course. भगवन्तः दत्तात्रेयस्य उपरि वक्तुं मया सह अपि न शक्यते इति अहं मन्ये, परन्तु मम गुरुजनाः ये वदति, दत्तात्रेय भगवन्तः 4 अंशात् जन्मं प्राप्नुवन्तः. प्रथमतः सर्वे जानाति ब्रह्मा च विष्णु च महेश्वरः च, परन्तु अपि च एक 4 अंशः अपि वर्तते. तत् अंशः गोमातायाः अंशः. कामधेनु अंशेन अपि दत्तात्रेय भगवन्तस्य जन्मः वर्तते. किं कारणेन इत्युक्ते, जननसमये एव दत्तात्रेय महोदय गर्भस्थ शिशुसमये एव 11 भ्राताः वर्तते. सूर्यः, विष्णुः, आदित्यः, दत्तात्रेयः, भगीरथः इत्युक्ते गंगावतरण भगीरथः नास्ति. भगीरथः एकं महर्षिः अपि वर्तते. भगीरथः अपि च बहु भ्राता भगिन्याः च वर्तते दत्तात्रेयाः. परन्तु दत्तात्रेय अवतरणं लोककल्याणार्थम् अभवत्. तत् कार्यं सम्पूर्णतायाः प्राप्त्यर्थम् अनघा इति पत्नी वर्तते. दत्तात्रेय महास्वामिनस्य पत्नी अनघा इति. अनघा इत्युक्ते देवभाषा मध्ये पत्नी इत्युक्ते सांसारिकपत्नी इति वक्तुं न शक्यते. पत्नी इति देवताभाषा मध्ये तद्देवतायाः आनन्दशक्तिः आन्तरिकशक्तिः इति. उदाहरणेन महाविष्णवस्य पत्नी महालक्ष्मी. महालक्ष्मी महाविष्णोः शक्तिरूपः इति एव. महाविष्णुः किं करोति? चालनं करोति, सृष्टि संरक्षणं करोति. संरक्षणार्थं किम् आवश्यकं? धनम्, अपि च रिसोर्सेस् इति किं वदामः तत् आवश्यकं. तत्कारणेन महाविष्णोः पत्नी महालक्ष्मी. महालक्ष्मी इत्युक्ते किं? रिसोर्सेस् किल. रिसोर्सेस् इत्युक्ते संस्कृते किं? अर्थः इत्युक्ते केवलं धनं. रिसोर्सेस् इत्युक्ते सर्वं. इट् कैन् बी इन् द फार्म् ऑफ ऊर्जा भवति, शान्तिः भवति, आहारं भवति. तत् सर्वं सृष्टि संरक्षणार्थम् आवश्यकं. दत्तात्रेय इत्युक्ते सम्पत्ति वा? सम्पत्ति इत्युक्ते अपि धनमेव. Wealth, no, sampati is wealth. आम्, धनमेव. अस्तु, चिन्ता मास्तु. दर्शयामः तत् किम् इत्युक्ते, दत्तात्रेय रूपः अपि बहु भिन्नं भवति. यथा पश्यति, त्रिमुखाः, षड्हस्ताः, 4 शुनकाः, एक गो. किमर्थम् एषः बहु विचित्ररूपः वर्तते इत्युक्ते, षड्हस्ताः षड् रिपूनां संकेतः. एकहस्ते 2 हस्तौ शङ्खचक्रौ, तदानन्तरं ढमरुः, त्रिशूलः, तदानन्तरम् अभयवरदहस्ताः भवन्ति. तदानन्तरं 4 शुनकाः, 4 वेदानां संकेतः. तदानन्तरं गो यत् वर्तते, दत्तात्रेय महास्वामिनस्य वाहनः, अपि च शुद्धभक्त्याः प्रतीकः. तत्र किं रिप्रेजेंटेशन् इत्युक्ते, यथा 4 वेदेषु अपि पठितवन्तः, ते शुनकेन समानः.
त्यागराजस्वामी वदति संगीतशास्त्रमु भक्ति विना यत्कोपि संगीतं जानाति यत्कोपि पूजा करोति भक्त्याः विना तत् सर्वं व्यर्थः इति दत्तात्रेयरूपः तदेव वदति वेदाः यदा सर्वे जानाति तत् शुनकेन समानः यथा शुद्धभक्तिः नास्ति परमात्मायाः सान्निध्यं प्राप्तुम् असाध्यम् इति एतत् समानः दत्तात्रेयस्य अन्यत् रूपः वर्तते कलियुगे दत्तात्रेयमहास्वामिनस्य 5 अवताराः वर्तते तत् बहु कांट्रोवर्शियल् वर्तते अहं न वदामि परन्तु गुरुचरित्रं मध्ये सद्गुरुचरित्रं मध्ये 2 वर्तते एक नृसिंहसरस्वती महास्वामिनः तदनन्तरं श्रीपाद श्रीवल्लभ महास्वामिनः ते द्वयोः गाणगापुर तदनन्तरम् आन्ध्रप्रदेशे बहु लीलां कृतवन्तः यथा अवकाशं वर्तते गुरुचरित्रस्य उपरि अहं भविष्यं मध्ये वदामि यथा समयं वर्तते अपि च आसक्तिः वर्तते अग्रिमवासरे यदि भवान् आगन्तुं शक्नोति चेत् कृपया वदतु बहु सम्यक् भविष्यति अहं वदामि बहु कार्यं वर्तते अस्तु अहं विश्वविद्यालयं समाप्य कार्यं मध्ये अस्मि अधुना एवमेव शनिवासरे गृहम् आगन्तुमेव 10 भवति अधुना अर्धदिनः भवति तत्कारणेन अहम् अधुना आगन्तुं शक्नोमि अस्तु अस्तु एवमेव अद्य वनजा महोदया अपि आगतवती वनजा महोदय एकं चित्रं चिनोतु तदनन्तरं 3 वाक्यानि तस्मिन् उपरि रचयतु कृपया किमपि एकं कर्तुं शक्यते वा अहं शिवस्य उपरि वदामि अस्तु एतत् चित्रं भगीरथस्य प्रयत्नं वर्णयति भगीरथः कश्चन सूर्यवंश कुलात् आगतवान् सूर्यवंशः एव अहं चिन्तयामि इदानीं विस्मृतवती भगीरथस्य पूर्वजाः ते इक्ष्वाकु खलु इक्ष्वाकु वा अहं सम्यक् न जानामि भगिनि ते which yajna was it राजसूयना अश्वमेधयज्ञं कृतवन्तः अश्वमेधयज्ञं कृत्वा तदश्वः इन्द्रः तदश्वं कपिलमुनेः आश्रमं स्थापितवान् कोऽपि यदि यज्ञे भग्नम् अस्ति चेत् सः सागरः आसीत् भगीरथस्य पूर्वजः सागरः आसीत् सः एव अश्वमेधयज्ञं कृतवान् किन्तु तदश्वः इन्द्रः तद् चोरयित्वा तद् कपिलमुनेः आश्रमं स्थापितवान् तदनन्तरं किम् अभवत् इत्युक्ते सागर महाराजस्य पुत्राः ते सहस्र अधिकपुत्राः आसन् ते कपिलमुनेः आश्रमं गत्वा तद् अश्वः तत्र दृष्ट्वा तद् नेतुं किमपि आक्रमणं कृतवन्तः कपिलमुनिः किमर्थम् आक्रमणं करोति इति सः अपि न जानाति तत् सर्वम् इन्द्रस्य वञ्चनम् इति सः न जानाति सः कपिलमुनिः तं शापं दत्तवान् तान् शापं दत्तवान् तान् इत्युक्ते सहस्र सागर महाराजस्य सहस्राधिकपुत्राः शप्त्वा स उक्तवान् यदि गङ्गायाः जलं तेषां शापं दत्तवान् ते नरकमेव प्राप्नोति मोक्षं तेषां न भवति इति तत्पश्चात् एकमेव पुत्रः आसीत् तस्य पुत्रः एव भगीरथः सः राजः अभवत् किन्तु
तस्य स्वप्ने बहु बृहत् अस्ति वा किञ्चित् लघु करणीयं वा यदि कर्तुं शक्नोति चेत् कृपया ओके करोतु। सः बहु प्रयत्नं कृत्वा तं कोऽपि अवदत् इत्युक्ते तव पूर्वजाः शापितवन्तः अतः यदि गङ्गा नदी भूमौ यदि गङ्गा नदी नयतुं शक्नोति तर्हि तेषां मुक्तिः भवति इति। अतः भगीरथः बहु प्रथमतः ब्रह्मदेवस्य उपासनं कृतवान्, पुनः शिवस्य उपासनं कृत्वा गङ्गा नदी अवतरितवती। तदेव चित्रम् इदानीं समापयामि। अस्मि अवशिष्टः ऐ थिङ्क् श्रीकान्त् महोदय, भवान् प्रयत्नं कर्तुम् इच्छति वा? Which one? किमपि किमपि सेकेण्ड् वन् द्वितीयचित्रम् अस्तु। एतत् कुत्रापि पठितवान् मनसे I can recall something that कृष्णः एतत् समयं चित्रस्य समये कृष्णः सपोज is searching for I am searching for something नवनीत अन्वेषणं कृतवान् वा? no मातः पृच्छति what are you doing किं कृतवान् इति किं करोति? I am कृष्णः वदति अहं गाः plural of cows गाः न no what is the plural गाः गावः okay गावः I am searching for the lost cows, that's what I wanted to say, but he is caught stealing the ghritam. That's all I would say. Okay, I think you want words for got caught, right? किं कृतवान् no what are you किं करोति? अहं गावः अन्वेषणं करोमि, परन्तु हस्ते नवनीतं दृष्ट्वा खादितन् आसीत् अस्तु खादित्वा सः अस्ति। अस्तु, धन्योस्मि श्रीकान्त् महोदय। अग्रे गच्छामः वा अथवा अन्य कोऽपि प्रयत्नं कर्तुम् इच्छति वा? तर्हि अग्रे गच्छामः। अत्र अग्रे किं भविष्यति? भवान् जानाति किं? श्यामला उक्तवती भास्करं प्रति। अहं हार्दिकस्य हस्ते छुरिकां दृष्टवती, यदा सः 1 घण्टा पूर्वं सौमित्रेण सह सम्भाषणं कृतवान्। एषः हार्दिकः, एषः सौमित्रः, एषा श्यामला। द्वौ अपि कुत्रापि न द्रष्टुं शक्यते। किं करणीयम्? अधुना भवान् अथवा भवती भास्करमेव खलु? भास्करस्य पात्रं स्वीकृत्य किं वक्तव्यम् इति चिन्तयित्वा वदन्तु सर्वे एकमेकं क्रमेण। छुरिकां नैफ् छुरिका ओके एषा छुरिका। Varun, explain once again please, I did not I need to explain. Okay, so I'm giving you a situation. I need you to put yourselves in the shoe. Take the patra of Bhaskar.
Okay, Bhaskar has just heard from Shamla that she saw Hardik having a knife in his hand when he was meeting Saumitra in a discussion 1 hour back. Okay, now Okay. the two of them are not to be seen anywhere, is what she's conveying to him. So now you are Bhaskar. What are you going to say, or what are you going to do? Okay. Okay. Dialogue वदतु basically conversation continue yes, करोतु. yes. संभाषणं. Bhaskar is the one holding the knife, is it? No. So okay, I'll explain again. So this is Bhaskar. Okay. This is Shamala. Shamala Okay. saw this happening. You are not. You did not witness this happening. Okay. Okay. You've received this information now. Now, what is your reaction? What will you say? What will you do? In Sanskrit. Okay. CCTV camera द्रष्टुं शक्यते. Anything. Take it in any direction. I'm fine with it. पौराणिकनाटकमेव कति भास्कराः सन्ति सृष्टिकरोतु. अत्र? सर्वे भास्कराः एव वा? सर्वे भास्कराः एव. यदि कोऽपि श्यामला अपि पात्रं स्वीकर्तुम् इच्छति चेत् श्यामला अहं स्वीकरोमि. श्यामलं स्वीकरोमि. opportunity अस्ति. Twist. Okay, that's a good point. Okay, श्रीकान्तः श्यामला अस्तु. अन्य कोऽपि श्यामला पात्रं धारयितुम् इच्छति वा? Even if we split equally, that's also going to be fun. Huh? एतत् कठिनमस्ति परन्तु रीचबल अस्ति. प्रयत्नं यदि वयं कुर्मः चेत् सम्यक् भवति. There is no Hardik and Saumitra. They are nowhere to be seen right now. So this happened in the past according to Shamala. We are going to find them, right? That's if you want to take it in that direction, we can find him. That's up to you, Mother. So each one will reveal that plot and then we can go ahead, or what? See, the plot is open. It's up to all of you what direction you want to take it. Okay, so We Shrikant can have Moday multiple plots. yeah, what exactly. you're So saying. Shrikant Moday has already said he's going to be Shamla. So any of you take up the role of Bhaskar, whatever you say, I think Shrikant will respond, right? Shrikant Moday? I'll try. अहं वदामि इदानीं. Astu. अहं So I भास्करं suggest वदामि. I am Shamla. I suggest that we call the police. We go to the police station. So Arakshakah. You're Bhaskar Moday? Sorry, you're Bhaskar? Yeah, I'm Bhaskar. Astu. Okay. So I'm telling Shamla that we will go to the police station. So Vayam, no? Or you could say Arakshakale. Abam. Vayam Arakshaka Stane. आरक्षकालय. Arakshakale. Should we go? Means गन्तव्यं. Gachavah va? Gantavya. Okay. किन्तु गन्तव्यं. can I say? Yeah. किन्तु त्वं मम भाषणं quickly, what is quickly? Jhatiti? Jhatati. शीघ्रम् त्वं मम भाषणं शीघ्रमेव विश्वासं कृतवान्. मामेव नैफ् अस्ति चेत् किं कृतवान्? what will you do? You are the knife. If suppose you have believed my words too easily, what if I have wait, so she's saying wait, you have trusted me so quickly. I have the knife myself. यदि अहम यदि छुरिका मामेव मम सह एव अस्ति चेत् मया if you're saying सह then तृतीय मया एव छुरिका मया सह छुरिका. which one is correct? Both are fine. Mama saha churika, maya eva mama eva churika, maya saha churika. मया सह चुरिका मम उपरि अस्ति चेत् त्वं किं करोति? So I am counter questioning Bhaskara. कोऽपि वक्तुं शक्यते वा? छुरिका प्रदर्शयतु श्यामला महोदय.
Why should I show? Now she gets back. Okay, let's go to the police station. अहं वदामि एतद् कः किमपि दृष्टवन्तं I was going to suggest alternative. कार्तिकस्य हस्ते एव खलु सौमित्रस्य अद्य गृहं गच्छ. Let us go to his house. जन्मदिवस आसीत्. Oh, I thought nice. the same. Nice. I love it. I thought you got a knife for that. Yeah. केक् कटनार्थं तं किमपि आनीतवान्. वनजा महोदय वास्तविकतया अहमपि एषः एक वीथि इति अहं चिन्तयामि. केक् इत्युक्ते अपूपम्. केक् इत्युक्ते अपूपम्. अपूपम्. ओ अपूपम् इत्युक्ते किं? केक्. अरे वाह. अहम् अपूपं खादितुम् इच्छामि. एतत् भास्कर sound nice actually. It sounds not very tasty. I know. अथवा Then Hardik says the cake is not. it's a उपसर्ग. It is not poop. Oh, it could be alpa poop. Can be used in many ways, no? There are shat prayogas for nai has shat prayogas. Also madhura pishtakam. एषः परन्तु एतत् भास्करः वदति या श्यामला वदति एतत् बिकास् श्यामला वदति किल मामेव सह मया एव सह छुरिका अस्ति चेत् किं करोति इति. परन्तु अहं पृष्टवान् प्रदर्शयतु, परन्तु न कृतवती. अतः अहं बहु दुःखं how do you connect the birthday connect करणीयं. श्यामला एव वदति वास्तविकतया सौमित्रस्य जन्मदिनम् अस्ति अद्य, अतः हार्दिकः छुरिकां धारयित्वा गतवान्. अहं परिहास्यम् एव कृतवती इति. Nice. No, another twist. वक्तुं शक्यते. Another twist is Hardika says the cake is not good. No, not Hardik. This one. And then the actual churika gets used. अन्यदपि वक्तुं शक्यते एतद् क्रीडानकचूरिकामेव. सौमित्रस्य पुत्राय सः किमपि आनीतवान्. कृते आनीतवान्. तं कृते आनीतवान् इति अपि वक्तुं शक्यते. अथवा जन्मदिनस्य पार्टी कार्यक्रमं न दातुम् इच्छति ते, अतः अन्तर्धानम् उत्सवः वा उत्सवः मेलनं. Party doesn't have a good translation, no? Yeah. कार्यक्रमं दातुं न इच्छति, अतः अन्तर्धानं भवन्. जन्मदिनस्य कार्यक्रमं. उत्सवः वक्तुं शक्यते. That sounds like a ribbon cutting ceremony. Yeah, there's no like appropriate word for it. Dalam is a word, but that's not the word. For party, Milanaha word suits well, right? मेलनं. उत्सव मेलनं वा? उत्सवः. जन्मदिवस मेलनं. जन्मदिवस उत्सवः. Utsava is fine, I think. It gives some joy. जन्मदिनस्य उत्सव. Utsava is also festival, right? So एतदपि वक्तुं शक्यते. हार्दिक तत्र नास्ति एव. श्यामला एव एतद् सौमित्रस्य हत्यां कृत्वा तस्य उपरि परिहास्यकारणार्थम् आरोपणं कृतवती. किन्तु सा न जानाति एतद् भास्करः सीक्रेट् आरक्षणः एव. अतः भास्करः वदति you have the right to remain silent. भवती what is the translation? मौनं.
भवती मौनं स्वीकर्तुं आवश्यकं स्वीकरणीयमेव भवत्या मौनं स्वीकरणीयं यदि भवत्या मौनं न स्वीकृतं तर्हि भवती जेल् इत्युक्ते किं जेल् गन्तुं कारागृहं गन्तुं no anything you say can be used against you so yat kinchitapi भवत्या उक्तं तद् भवत्या उपरि आगन्तुं शक्यते वा पुनर्प्रयोगं भवति that's nice we have to praise the whole thing in Sanskrit. Anything you do will be used against you in a court of law. न्यायालये भवत्या what's it प्रतियोगी रूपेण तस्य प्रयोगः कर्तुं शक्यते सम्यक् महोदय Now this is actually good. I think one whole session for us writing a play together. We can write a play. For it. In fact, if Anand Moday had come, I would have definitely caught him for that script also. But okay, anyway. Yeah. It's a very good exercise. Oh, Kavya Moday api agatavati. We should actually do movie. I am all for it. I am all for every idea. Oh, you want to produce it, huh? See, whatever salary I have, I can try. Astu. Namaste, Kavya Moday. Namo Namaha. Astu. Agre gachamah va? Kevala 12 निमिषाः एव सन्ति. अहं न्यायस्य उपरि मया करणीयं किन्तु तद् पीपीटी एव कोऽपि बाधः नास्ति महोदय. अग्रिमशनिवासरे आगच्छतु कृपया. अग्रिमशनिवासरे करोमि. सीमा महोदय 5 निमिषानि एकनिमिषं निमिषं नपुंसकलिङ्गं खलु 5 निमिषानि श्रवणसंस्कारः. कोऽपि रिसोर्सेस् विषये उक्तवान् खलु संसाधनी इस् अ वर्ड. संसाधनी ओ नमीश महोदय संसाधनी अस्तु अस्तु. श्रवणसंस्कारस्य उद्देश्यं संस्कृतभाषायाः प्रवाहं प्राप्तुं भवति. कृपया व्याकरणं वा शब्दार्थं वा ध्यानं न कुर्वन्तु. व्यवसायः व्यापारः किं? व्यावसायिकं वाणिज्यिकं औद्योगिकं वा कार्यं कुर्वन्ती संस्था वा उद्यमशीलं संस्था वा इति वर्णयितुं शक्यते. विभिन्नकारकाणाम् आधारेण भिन्नाः प्रकाराः व्यापाराः भवितुम् अर्हन्ति. केचन लाभार्थिनः केचन अलाभार्थिनः च. तथैव तेषां स्वामित्वेन अपि परस्परं भिन्नाः भवन्ति. यथा एकलस्वामित्वं निगमाः इत्यादयः सन्ति. व्यापारः अपि लाभाय विक्रयणस्य अभिप्रायेण उत्पादनं वा सेवां वा प्रदातुं वा प्रयत्नं क्रियाकल्पाश्च. व्यापारः व्यावसायिकक्रिया कलापं कुर्वन् उद्यमशीलं संस्थां निर्दिशन्ति. ते वाणिज्यिकम् औद्योगिकम् अन्ये वा भवितुम् अर्हन्ति. लाभार्थिनः व्यापारिकसंस्थाः लाभं प्राप्तुं व्यापारं कुर्वन्ति. अलाभकारी संस्थाः तु दानकार्यार्थं कुर्वन्ति. व्यावसायिक स्वामित्वं एकलस्वामित्वं निगमाः इत्यादयः सन्ति. व्यापाराः लघुपरिमाणे वा बृहत्परिमाणे वा भवितुम् अर्हन्ति. विश्वस्य केचन बृहत्तमाः व्यापाराः अमेज़ान् वाल्मार्ट् च सन्ति. व्यवसायानां प्रकाराः. कयश्चित् प्रकारस्य
पदानुक्रमस्य अथवा नौकरशाह्याः अनुसारं विविधाः व्यवसायाः सङ्घटिताः भवन्ति। एतेषु व्यवसायेषु पदानाम् एकः प्रथागतः भूमिका उत्तरदायित्वं च भवति। व्यापारपरिभाषानुसारं वयं पश्यामः यत् विभिन्नाः प्रकाराः व्यापाराः सन्ति। एकलस्वामित्वं, सोल् प्रोप्रैटरशिप् बेसिकली। एतादृशे व्यापारे एकः एव व्यक्तिः व्यापारस्य स्वामित्वं करोति, तस्य सञ्चालनं च करोति। स्वामिनः व्यापारस्य च मध्ये किमपि प्रकारस्य विच्छेदः नास्ति, विधिविच्छेदः नास्ति। it's a mistake over here. एवं कानूनी प्लस करदायित्वस्य भारः स्वामिनः उपरि भवति। यथा नाम सूचयति मिलित्वा स्वामित्वं, यथा नाम सूचयति एषः एकः व्यापारः यत्र द्वौ वा अधिकाः जनाः एकत्र चालयन्ति। भागिनः संसाधनं धनं च आनयन्ति, ततः लाभहानिभागाः तेषु विभक्ताः भवन्ति। निगमः, अस्मिन् व्यापारे व्यक्तिसमूहः एकत्र अस्ति। समापयामि। धन्यवादः। धन्यवादः। अधुना 7 निमिषानि सन्ति। शब्दानि सन्ति। आमाम्, बहुत सम्यक्। धन्योस्मि सीमा महोदय। अहम् अधुना शीघ्रं वीरकम्परायचरितम् उपरि किञ्चित् प्रस्तावना ददामि। वास्तविकतया श्रीनिधि महोदय अद्य यदि आगतवती चेत् सा एव एतत् सर्वम् उक्तवती, नाट् उक्तवती, वदति। परन्तु अद्य आरभ्य वयम् अस्माकं चरित्रम् अर्थात् भारतस्य चरित्रं, तस्मात् उत्पन्न वंशचरिताः, राजकथाः, पुराणाः सर्वं शनैः विचिनुमः। We will select some, nice things from our Puranas or from our histories, and I'm using the word charitram and not itihasa very purposefully here. आङ्ग्लभाषायां हिस्ट्री अहम् इतिहासम् इति अनुवादं न स्वीकरोमि, अतः अहं चरित्रम् इति वदामि। अतः अस्मिन् काव्ये भारतायाण, that is Bharatayana is another way of saying like a lineage or a history or a genealogy, something like that. So Bharatayanasya khanda rupena pradarshayami. Ganga Devya virachita Madhura Vijayam iti mahatvapoornam kavyam patitum arabhamanah. Shri Ganga Devi Vijayanagarasya tadanim shasakasya Kampannasya patni asit. So Shri Ganga Devi was the wife, the queen of the then reigning ruler of the Vijayanagar Empire. His name was Kampanna. श्रीनिध्या अस्याः कल्पना अपि च प्रेरणा अस्ति एषः प्रयत्नस्य, परन्तु सा अद्य प्रस्तुतिं कर्तुं न शक्नोति। सा अस्माकम् अग्रिमसप्ताहे एकं प्रस्तावना दास्यति। गङ्गादेव्या विरचित मधुरविजयम् अथवा वीरकम्परायचरितम् इति नाम काव्यः आसन्न 70 वर्षाः पूर्वं निर्मितम् आसीत्. So it is 700 years from today. Again, I'm not using the English, CE and all that. I'm saying with respect to today, it's 700 years back. अस्मिन् काव्ये के वर्णितं सन्ति? विजयनगर साम्राज्यस्य तमिळ प्रदेशेषु शासनं कथम् अभवत् इति अस्ति। म्लेच्छ शासनात् मदुरै मोचनस्य च कारणानि अत्र सन्ति। राजा कम्पन्नस्य वंशस्य विषये उल्लेखितम् अस्ति।
अतः बुक्कहरिहरयोः उल्लेखः अस्ति। गङ्गादेव्या सह कम्पन्नस्य विवाहश्च वर्णितः अपि अस्ति। तस्मिन् समये दक्षिणभारतस्य राजनैतिकस्थितिः, विजयनगरस्य म्लेच्छाम् उपरि आक्रमणं, मदुरै सुल्तानस्य हननम्, अपरं च मदुरै राज्ये पुनः सनातनधर्मस्य स्थापना वर्णितः अस्ति। विजयनगरस्य अपि उपरि अपि वर्णितम् अस्ति। अस्तु, अग्रे गच्छामः। अद्य वयं प्रथमसर्गस्य षड् वृत्त्यामेव स्वीकुर्मः। अत्र मङ्गलाचरणरूपेण एव अस्ति। गङ्गादेव्याः तासां कवीनां प्रति नमनं करोति। सो प्रथम वृत्ति, कल्याणाय सतां भूयात् देवो दन्तावलाननः शरणागतसङ्कल्प कल्पना कल्पपादपः। यदि समयः अस्ति चेत् अहं किञ्चित् अस्मिन् उपरि चर्चामपि कर्तुम् इच्छामि, परन्तु अद्य कर्तुं न शक्यते। अतः अहं किञ्चित् भावार्थः अपि वदामि। प्रथमः अत्र किम् अस्ति अर्थः, यः गजवदनो देवः अर्थात् गणेशः कल्पवृक्ष इव शरणागतानां मनोरथान् पूरयति. So just like the kalpavriksha tree, O Lord Ganesha, who always fulfills desires and wishes, sa sajjananam krite shubho bhuyat. May you always continue to do good for the good people, sajjan folks. द्वितीयः, स्रष्टुः स्त्री पुंस निर्माण मातृका रूपधारिणौ प्रपद्ये प्रतिबोधाय चित्प्रकाशात्मकौ शिवौ। अर्थः, ज्ञानार्थम् अहं सविनयं शिव पार्वती परमेश्वरौ नमामि. So first she prays to Ganesha, now she is praying to Parvati and Parameshwar. And how she is describing them is Parvati Parameshwarau yau Vishwachetanayaha prakasham bibhratau. So they carry this Vishwachetana, so consciousness, right? The universal consciousness, they are carrying it. Not just that, Nara Nari Nirmanartham Srashtuhu Adarsha Rupau cha staha. They are like the model male and female tattva, how a nar should be and how a nari should be. Tritiya, Mahakavi Mukhambhoja Mani Parasharikam Chaitanya Jaladhi Jyotsnam Devim Vande Saraswati. So first it was Ganesha, then it was Parvati Parameshwar, now it's Saraswati. So now she is praying to Saraswati. And what is she saying? Aham tam devim saraswatim pranamami ya mahakavinam kamala vadaneshu vasati. So the one who sits like in the lotus-like mouth of the scholars, of the kavis, just like yatha ratna panjare sharika pakshi nivasati. So just as I'm not sure what exactly the sharika bird is. I think it's a beautiful bird that sings, is what I'm understanding. That is, adorned in a beautiful cage, golden cage. And here, cage is not necessarily in a negative sense. So, yacha vishwa buddhi samudre chandrika iva karyam karoti. So again, in the vishwa buddhi, in the I think in the universal consciousness, maybe I'm not wrong, or samudra. So in the ocean of universal consciousness, maybe I'm saying the incorrect translation, but she is like the chandrika. She is the moon that illuminates it. Fourth one, Chaturtha, asadharana savargyam vilasat sarvamangalam
त्रियाशक्तिगुरुं वन्दे त्रिलोचनम् इव अपरम्। अर्थात अहम गुरुक्रियाशक्तिं नमामि यो ज्ञानवान् यथा त्रिलोचनस्य, त्रिलोचना इत्युक्ते शिवः, त्रिलोचनस्य पार्श्वे सर्वमङ्गला, सर्वमङ्गला इत्युक्ते पार्वती, उभौ शोभेते तेजस्वीं, तथैव मम गुरु यस्य नाम क्रियाशक्ति इति अहं चिन्तयामि. So she is now praying to her guru Kriyashakti, who shines brightly just as Parvati and Parameshwara do with their tejas, their shining, their tejasvi, right? So in the same way, she's doing a comparison. Let's go to the fifth one. Panchama. Chetasostu prasadaya satam प्राचेतसो मुनिः पृथिव्यां पद्य निर्माण विद्यायाः प्रथमं पदम्. अत्र मुनिः कः? वाल्मीकि. सः वाल्मीकि मुनिः यः काव्यस्य पृथिव्यां प्रथमं पदम् इव अस्ति. He's like Adi Yogi. He is like the first one when you think of Kavya on this earth. Saha sarvada satam manasi prasannatam aniyat. May he continue to bring happiness in the minds of the valorous, in the minds of those who are good people. Satam. Okay. Last one. Antima vritti. Vayasike giram गुम्फे पुण्ड्रेक्षाविव लभ्यते सद्यः सहृदयाहादि सारः पर्वणि पर्वणि. अर्थात यथा इक्षुदंडस्य प्रतिसंयुक्तात्. So now ikshudanda is your sugar cane. So just as in each joint, no matter where you break your ikshudanda, madhuro rasaha pravahati. So no matter where you break your sugar cane, it is sweet. Tathaiva vyasasya mahabharatasya pratyek bhage madhuram saram asti. So she is comparing the sweetness of Mahabharat with the consistent sweetness of a sugar cane, no matter where you enter into the story or where you bite into the sugar cane. And here there is this very nice play of words here. So this is about Madurai, right? So she's using the term Madhuratvam again to bring that comparison between Mahabharata, which was for Dharma, and Vijayanagar's defeating the Madurai Sultanate again to establish Dharma. So atra Madurai Rajasya Madhuratva Pradarshitam Asti Utpreksha Rupena. Utpreksha means metaphor. यथा महाभारतं धर्मस्य युद्धम् आसीत् तथैव विजयनगरस्य म्लेच्छात्मोचनमपि. अस्तु, अत्र वयं स्थापयामः. अग्रिमशनिवासरे पुनरावृत्तिं कुर्मः मधुरविजयस्य. बहु सम्यक् महोदय. धन्यवादः. अस्य ग्रन्थस्य परिचयः कथम् अभवत्? श्रीनिधि महोदय एव उक्तवती, परन्तु सा तस्याः स्वास्थ्यं सम्यक् नास्ति, अतः सा आगन्तुं न शक्नोति. अस्तु, वनजा महोदय. प्रहेलिका अपि अस्ति, परन्तु समयम् अस्ति वा? अस्ति. यदि मया गन्तव्यं, किन्तु श्रोतुमपि इच्छामि. अस्तु अस्तु, एकनिमिषं. श्रीकान्त महोदय, भवान् एव स्क्रीन् शेर् करोतु. प्रहेलिका दृष्टुं एतत् this was last week's. I thought it was simple. Anyway, उच्चिष्टः ಎಷ್ಟು ಪ್ರೇಮ ಸಂಕಟಂ ಎಷ್ಟು. No. दृश्यते वा? एतत् it's not visible. दृश्यते. It is like the mathematical
equation. So the opposite, the ends will match and the middle ones will match. So Prema Sankata, what can be Prema Sankata that equals leftovers and something else? Uchishta is to prema as sankatam is to something, correct? Yeah, so the ends will match if you remember the श्रीकांत महोदय A by B भवान् is equal to विना C. गणितं प्रति No, I thought it is simple because I was making अटनं करोति so many. एतत् anyway उत्तरम् एतत् पिशाची और प्रेतः. So कथं पिशाची और प्रेता. कथं भवति? So what I thought was any ghost or any pishachi haunts you, that is leftover love. It is coming back because it loves you, not because it wants to. So it is a lovely torture. So Prema Sankatam is the leftovers of the pishachi. I think that matches well with Jyotisham also, if I'm not wrong. Pishachi Yogam. Oh, I don't know. Yeah. Anyway, last I think Pishachas, they are supposed to eat leftovers or dead. Yeah, Uchishta Pishacha is like a vampire kind of, but Preta is basically the leftover of the dead. Something Pishachi, Preta. Preta is correct, I think. Anything. Etat ayam varasya. I didn't know what is the word for tap dancing, so I used tapanutya. So I'm not using tap dancing. And